सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदके सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासमवातालयेशमनिशं हृदि भावयामि। नवमस्य दशकस्य तृतीयः श्लोकः। अमुष्य हि सरोरुहः किमपि कारणं सम्भवेदिति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीस्त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान्। पदच्छेदः। अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः सः खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयम् अतिमोहनं न तु कलेवरं दृष्टवान्। अन्वयः। अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् हि इति स्म कृतनिश्चयः प्रौढधीः सः खलु स्वयोगबलविद्यया नालरन्ध्राध्वना समवरूढवान् अतिमोहनं त्वदीयं कलेबरं तु न दृष्टवानेव। कमलोद्भवः पुनश्च एवं निश्चितवान् इत्याह। अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति निश्चितवान् सः। अमुष्य मदधिष्ठितस्य मदधिष्ठानभूतस्य अस्य। अदस् शब्दः नपुंसके षष्ठी विभक्तौ एकवचने अमुष्य अमुयोः अमीषाम् अमुष्य अस्य हि अयं वाक्यालङ्कारे सरोरुहः कमलस्य सरोरुहम् इति अकारान्त नपुंसकशब्दः प्रसिद्धः। अत्र परन्तु हकारान्तात् सरोरुः शब्दात् षष्ठी एकवचनं रूपम्। प्रथमा विभक्तौ सरोरुट् सरोरुही सरोरुहि कमलस्य सरोरुहः अधस्तात् किमपि किञ्चित् कारणम् अधिष्ठानं सम्भवेत् हि समुपसर्गात् भूधातोः सम्भावनायां लिङ्लकारे परस्मैपदे प्रथमपुरुषैकवचनम्। अस्य सरोरुहस्य कश्चित् आश्रयो भवेत्। सरोरुहः कार्यत्वात् कार्यस्य च कारणं विना असम्भवाच्च कार्येण कारणम् अनुमीयते इति भावः। सरलतया कार्यमस्ति चेत् कारणं भवति इति अनुमानम्। सम्भवेत् हि इति स्म अनेन प्रकारेण स्म अयं पादपूरणार्थकः। कृतनिश्चयः कृतः निश्चयः येन सः निश्चयवान् इत्यर्थः। कृतनिश्चयः पुनः सः कीदृशः प्रौढधीः प्रौढा धीः यस्य सः प्रवृद्धा प्रगल्भा धीः ऊहापोहनिपुणा बुद्धिः बुद्धिमान् सः ब्रह्मा खलु अयं तु अर्थे। एवं निश्चितवतः ब्रह्मणः प्रवृत्तिम् आह स्वयोगबलविद्यया नालरन्ध्राध्वना समवरूढवान् सः प्रौढधीः नालरन्ध्राध्वना नालस्य रन्ध्रं तदेव अध्वा तेन कमलदण्डस्य सुशिरम् एव मार्गः अध्वा मार्गः तेन कमलनालस्य सुशिररूपेण मार्गेण समवरूढवान् सम्यक् अवरोहणं कृतवान्। कथं बुद्धिसामर्थ्ये सत्यपि सुसूक्ष्मरन्ध्रप्रवेशः कथं सम्भवेत् इति चेत् आह स्वयोगबलविद्यया स्वस्य योगबलेन तपोबलेन विद्यया आत्मज्ञानेन च स्वयोगबलसहितया विद्यया तपः शक्त्या सम्पादितया ज्ञानशक्त्या तपसा विद्यया च प्राप्त ऐश्वर्यः सन् इति भावः। तपसा विद्यया च प्राप्त ऐश्वर्यतया
अतिसूक्ष्मशरीरः भूत्वा तत् सरोरुहनालरन्ध्रं प्रविष्टवान्। सूक्ष्मरन्ध्रप्रवेशसामर्थ्य हेतुरयम्। परन्तु समवरूढवान् सः अतिमोहनं त्वदीयं कलेवरं तु न दृष्टवानेव। अतिमनोहरम् अतिमोहनम् अत्यर्थं मोहनम् अत्यन्तं सुन्दरम् अतिशयेन जगन्मोहनं लोकोत्तर सौन्दर्ययुक्तं त्वदीयं त्वत्सम्बन्धि कलयवरं तु दिव्यमङ्गलविग्रहं मूर्तिं तु न दृष्टवानेव। तु शब्दः अयं विशेषे। स्वयोगबलेन प्राप्ताः विद्याः सर्वाः अपि निरर्थकाः सम्पन्नाः इति ब्रह्मणः आशङ्कां तु शब्दः सूचयति। न दृष्टवानेव न ददर्श एव। बहिर्मुखैः व्यापारैः भगवतः कलेबरं दुष्प्रापम् अस्ति। भागवतश्लोकं पश्यामः। स इत्थमुद्वीक्ष्य तदब्जनालनाडीभिरन्तर्जलमाविवेश नार्वागतस्तत्खरनालनालनाभिं विचिन्वंस्तदविन्दताज। सः इत्थम् उद्वीक्ष्य चिन्तयित्वा तदब्जनालनाडीभिः नालरन्ध्राध्वना इति यथा नारायणीये उक्तम् एवम् अन्तर्जलं जलमध्यम् आविवेश प्रविष्टवान्। तत् खरनालनालनाभिं कमलनालस्य नाभिम् उत्पत्तिस्थानं विचिन्वन् मार्गयन् अजः सः ब्रह्मा अर्वागतः अपि सर्वगः अपि सर्वत्र अन्वेषणं कुर्वन्नपि तत् न अविन्दत उद्भवस्थानं न प्राप्तवान्। अत्र नारायणीयसारं पश्यामः। मदधिष्ठानभूतस्य पद्मस्य अवश्यं किमपि कारणं सम्भवेत् इति निश्चयवान् धीमान् सः ब्रह्मा स्वस्य तपसा आत्मज्ञानेन च कमलनालस्य सुषिररूपेण मार्गेण अवरोहणं कृतवान्। तथापि भगवतः अतिमोहनं दिव्यमङ्गलविग्रहं न दृष्टवान्। अमुष्य हि सरोरुहः किमपि कारणं सम्भवेदिति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीस्त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान्। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।